ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಶ್ರೀ ಅನ್ನುವುದು ತಾಯಿಯ ಇನ್ನೊಂದು ಹೆಸರು ಇವತ್ತು ಲಕ್ಷ್ಮಿ ಪಂಚಮಿ ಈ ದಿನ ನಾವು ಬ್ರಹ್ಮದೇವರೇ ಬರೆದ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿ ಕವಚ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ನಂಬಿಕೆ ಮತ್ತು ಭಕ್ತಿಯಿಂದ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ಸಂಕಷ್ಟಗಳಿಂದ ಮತ್ತು ಆಪತ್ತುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಮಹಾಧನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮಹಾಧನ ಅಂದರೆ ಅಪಾರಧನ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ದರಿದ್ರತೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ವಿವಾಹದ ಅಭಿಲಾಷೆ ಇರುವವರಿಗೆ ಯೋಗ್ಯವದು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಯಾರು ಜ್ಞಾನಿ ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಪ್ರಕೃತ್ಯ ಚ ಕರ್ಮ ಸರ್ವಶಃ ಯಹ ಪಶ್ಯತಿ ತಾತ್ಮನ ಅಕರ್ತಾರಂ ಸ ಪಶ್ಯತಿ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಸಕಲ ಕರ್ಮಗಳು ಸರ್ವ ಪ್ರಕಾರವಾಗಿ ಪ್ರಕೃತಿಯಿಂದಲೇ ಮಾಡಲ್ಪಡುತ್ತವೆ ಎಂತಲೂ ಆತ್ಮನು ಅಕರ್ತನೆಂತಲೂ ಅರಿತವನೇ ಜ್ಞಾನಿಯೂ ಆಗಿರುತ್ತಾನೆ ಎಂದು ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ಲಕ್ಷ್ಮಿತಾಯಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಮಹಾಧನ पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं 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 चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं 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 चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् धनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं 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 चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं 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 चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं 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 चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वभू महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वभूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः दना धना धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति थना विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् हाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् धनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वहूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूम् महाधनप्रदं चैव पठितव्यं सुकार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेद् वधूम्